హాయ్ ఫ్రెండ్స్, ఇక్కడ నా ఫ్రెండ్ నేను పూజలో కూర్చొని చూస్తున్నాం. ஓடத்தில் இருப்பது என்ன என்று கேட்டார். அவனும் அந்த பிரம்மச்சாரியிடம் உண்மையை மறைக்க எண்ணி அதில் தனுஷ்கா இங்க வாடா स्वस्ति न इंद्रो वज्रस्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु। ॐ शान्ति शान्ति शान्तिः। यों पा पुष्पं वेद पुष्पवान् प्रजावान् पस्मान् भवति चन्द्रमा वा अपपुष्पं पुष्पवान् प्रजावान् पस्मान् भवति एवं वेद। यों पा मायतनं वेद आयतनवान् भवति एवं वेद। रूपमायतनं वेद आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायुरायतनम् आयतनवान् भवति एवं वेद। रूपमायतनम् आयतनवान् भवति एवं वेद। रूपमायतनं वेद आयतनवान् भवति पर्जन्यो वा अपमायतनम् आयतनवान् भवति यत्पर्जन्यस्य मायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्य मायतनम् आयतनवान् भवति एवं वेद। रूपमायतनं वेद आयतनवान् भवति संवत्सरस्यो वा अपमायतनम् आयतनवान् भवति यस्संवत्सरस्य मायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्य मायतनम् आयतनवान् भवति एवं वेद। रूपमायतनं वेद आयतनवान् भवति। ॐ राजाधिराजाय प्रसय्य साहिनीः नमो वयं वै श्रवणाय कूर्महे समे कामान् कामकामाय मह्यम् कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः। ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् तश्चरति भूतेषु गुहायां विश्वमूर्तिषु त्वं यज्ञस्त्वं वषट्कारस्त्वं इन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मस्त्वं प्रजापतिः त्वं ददापो ज्योतिरसं मतं ब्रह्मभूर्भुवस्सुवरो। ఇక్కడ 3 సార్లు చుట్టూ తిరగమని, అంటే మనం ఇలా రౌండ్గా తిరుగుతాం కదా, 3 సార్లు తిరగమని చెప్పారు. అందరూ తిరుగుతున్నారు మొత్తం అంతా. मंगलम कौशलेन्द्राय महनीय गुणात्मने चक्रवर्ती तनुजाय सर्वभौमाय मंगलम वेद वेदांत वेद्याय मेघस्य अमरमूर्तये पुष्पामोहरूपाय पुण्यश्लोकाय मंगलम गोविंदा गोविंदा गोविंदा
లక్ష్మీ నమోస్తుతే సర్వదేవి నాన అలంకార భూషితే జగస్తుతి జగన్నాథ మహాలక్ష్మీ నమోస్తుతే మహాలక్ష్మి అష్టకం స్తోత్రం ఎక్కడే భక్తి మాత్రం సర్వశక్తి నమోస్తోత్రం సర్వశక్తి నమోస్తోత్య తీసి పెట్టేస్తే నెక్స్ట్ వీడియోలో కలుసుకుందామండి. థ్యాంక్ యూ.